सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन्नमस्ते इति श्रीमद्भागवतमहापुराणं षष्ठस्कन्धः अथ पञ्चमोऽध्यायः। श्रीशुक उवाच तस्यां स पाञ्चजन्यां वै विष्णुमायोपबृंहितः हर्यश्वसंज्ञानयुतं पुत्रान् जनयद्विभुः अपृथग्धर्मशीलास्ते सर्वे दाक्षायणा नृप पित्रा प्रोक्ताः प्रजाः सर्गे प्रतीचिं प्रययुर्दिशम् तत्र नारायणसरः तीर्थं सिन्धुसमुद्रयोः सङ्गमो यत्र सुमहन् मुनिसिद्धनिषेवितं तद्भुपस्पर्शनादेव विनिधूतमलाशयाः धर्मे पारमहंस्ये च प्रोत्पन्नमतयोऽप्युत तेऽपि रेतपयेवोग्रं पित्रादेशेन यन्त्रिताः प्रजाविवृद्धये यत्तान् देवर्षिस्तान् ददर्शः उवाच चातहर्यश्वाः कथं स्रक्ष्यत वै प्रजाः अदृष्टवान्तं भुवो यूयं बालिशा भतपालकाः ततैकपुरुषं राष्ट्रं बिलं चाधृष्टनिर्गमं बहुरूपां स्त्रियं चापि पुमांसं पुंश्चलीपतिं नदीम् उभयतो वाहां पञ्चाद्भुतं गृहं क्वचिद्धंसं चित्रकथं क्षौरपव्यं स्वयं भ्रमिं कथं स्वपितुरादेशम् अविद्वांसो विपश्चितः अनुरूपमविज्ञाय अहो सर्गं करिष्यत। श्रीशुक उवाच तन्निशं यातहर्यश्वा औत्पत्तिकमनीषया वाचः कूटं तु देवर्षेः स्वयं विममृषुर्धियाम् भूहक्षेत्रं जीवसंज्ञं यदनादिनिजबन्धनम् अदृष्ट्वा तस्य निर्वाणं किमसत्कर्मभिर्भवेत् एक एवेश्वरस्तुर्यो भगवान् स्वाश्रयः परः तमदृष्ट्वा भवं पुंसः किमसत्कर्मभिर्भवेत् पुमान्नैवैति यद्गत्वा बिलस्वर्गं गतो यथा प्रत्यग्धामाविदयिह किमसत्कर्मभिर्भवेत् नानारूपात्मनो बुद्धिः स्वैरिणीव गुणान्विता तन्निष्ठामगतस्येह किमसत्कर्मभिर्भवेत् तत्सङ्गभ्रंशितैश्वर्यं संसरन्तं कुभार्यवत् तद्गतिरबुधस्येह किमसत्कर्मभिर्भवेत् सृष्ट्यप्ययकरीं मायां वेलाकुलान्तवेगितां मत्तस्य तामविज्ञस्य किमसत्कर्मभिर्भवेत् पञ्चविंशतितत्त्वानां पुरुषोऽद्भुतदर्पणम् अध्यात्मम् अबुधस्येह किमसत्कर्मभिर्भवेत् ऐश्वरं शास्त्रमुत्सृज्य बन्धमोक्षानुदर्शनं विविक्तपदमाज्ञाय किमसत्कर्मभिर्भवेत् कालचक्रं भ्रमिस्तीक्ष्णं सर्वं निष्कर्षयज्जगत् स्वतन्त्रमबुधस्येह किमसत्कर्मभिर्भवेत् शास्त्रस्य पितुरादेशं यो न वेदनिवर्तकम् कथं तदनुरूपाय गुणविश्रम्भ्युपक्रमेत् इति व्यवसिता राजन् हर्यश्वा एकचेतसः प्रययुस्तं परिक्रम्य पन्तानम् अनिवर्तनम् स्वरब्रह्मणि निर्भात ऋषिकेशपदाम्बुजे अखण्डं चित्तमावेश्य लोकाननुचरन् मुनिः नाशं निशम्य पुत्राणां नारदाचीलशालिनाम् अन्वतप्यतकशोचन्
सुप्रजस्त्वं शुचां पदं स भूयाः पाञ्चजन्यायाम् अजेन परिसान्त्वितः पुत्रान् जनयद्दक्षः शबलाश्वान् सहस्रशः तेऽपि पित्रा समादिष्टाः प्रजाः सर्गे त्रिधौ व्रताः नारायणसरोजग्मुः यत्र सिद्धा स्वपूर्वजाः तदुपस्पर्शनादेव विनिर्धूतमलाशयाः जपन्तो ब्रह्मपरमं ते पुस्तेऽत्र महत्तपः अभक्षाः कतिचिन्मासान् कतिचिद्वायुभोजनाः आराधयन् मन्त्रमिमम् अभ्यस्यन्त इडस्पतिम् ॐ नमो नारायणाय पुरुषाय महात्मने विशुद्धसत्त्वधिष्ण्याय महाहंसाय धीमहि इति तानपि राजेन्द्र प्रतिसर्गदियो मुनिः उपेत्य नारदः प्राह वाचः कूटानि पूर्ववत् दाक्षायणा संशृणुत गदतो निगमं मम अन्विच्छतानुपदवीं भ्रातॄणां भ्रातृवत्सलाः भ्रातॄणां प्रायणं भ्रातां योऽनुतिष्ठति धर्मवित् स पुण्यबन्धुः पुरुषो मरुद्भिः सह मोदते एतावदुक्त्वा प्रययो नारदो मोगदर्शनः तेऽपि चान्वघं मन्मार्गं भ्रातॄणाम् एव मारिष सध्रीचीनं प्रतीचीनं परस्यानुपतं गताः नाद्यापि ते निवर्तन्ते पश्चिमायामिनीरिव एतस्मिन् काल उत्पातान् बहून् पश्यन् प्रजापतिः पूर्ववन्नारदकृतं पुत्रनाशाम् उपाशृणोत् शुक्रोदनारदायासौ पुत्रशोकविमूर्छितः देवर्षिम् उपलभ्याः रागाद्विस्फुरिताधरः दक्ष उवाच अहो असाधो साधूनां साधुलिङ्गेन नस्त्वया असाध्वकार्याभगानां भिक्षोर्मार्गः प्रदर्शितः ऋणैस्त्रिभिरमुक्तानाम् अमीमांसितकर्मणां विघातश्रेयसः पाप लोकयोरुभयोः कृतः एवं त्वं निरनुक्रोशो बालानाम् अतिबिद्धरेः पार्षदमध्ये चरसि यशोहानिरपत्रपः ननु भागवता नित्यं भूतानुग्रहकातराः ऋते त्वां सौहृदग्नं वै वैरङ्करमवैरिणां नेतं पुंसां विरागः स्यात् त्वया केवलिना मृषा मन्यसे यद्युपशमं स्नेहपाशनिकृन्थनम् नानुभूय न जानाति पुमान् विषयतीक्ष्णतां निर्विद्येत स्वयं तस्मात् न तथा भिन्नदिः परैः यन्नस्त्वं कर्मसन्धानां साधूनां गृहमेधिनां कृतवानसि दुर्मर्शं विप्रियं तव मर्षितं तन्तुकृन्तनयन्नस्त्वम् अभद्रमचरः पुनः तस्मात् लोकेषु ते मूढ न भवेद्भ्रमतः पदम् श्रीशुक उवाच प्रतिजग्राह तद्बाढं नारदः साधुसम्मतः एतावान् साधुवादो हि तितिक्षेतेश्वरः स्वयम्। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारदशापो नाम पञ्चमोऽध्यायः। नारायणाखिलगुरु भगवन्नमस्ते।